श्रीशुक उवाच अंशुमांसतपस्तेऽपि गङ्गानयनकाम्यया कालं महान्तं नाशक्नोत् ततः कालेन संस्थितः दिलीपस्तत्सुतस्तद्वद्दशक्तकालमे इमान् भगीरथस्तस्य पुत्रस्तेपे सुमहत्तपः दर्शयामास तं देवी प्रसन्ना वरदास्मिते इत्युक्तः स्वामभिप्रायं सशंसावनतो नृपः कोऽपि धारयिता वेगं पतन्त्यामे महीतले अन्यथा भूतलं भित्त्वा नृपयस्य रसातलं किं चाहं न भुवं यस्य न रामय्या मृजन्त्यगं मृजामि तदगं कुत्र राजंस्तत्र विचिन्त्यतां भगीरथ उवाच साधवोन्यासिनः शान्ता ब्रह्मिष्टा लोकपावनाः हरन्त्यगं तेऽङ्गसङ्गाब्धे स्वास्थ्यगविद्धरेः धारयिष्यति ते वेगं रुद्रस्त्वात्मा शरीरिणां यस्मिन्नोतमिदं प्रोतं विश्वं साठीवतन्तुषु इत्युक्त्वा स नृपो देवं तपसा तोषयच्छिवं कालेनाल्पीयसा राजं तस्य सह समतुष्यत तथेति राज्ञाभिहितं सर्वलोकहितः शिवः दधाराव्यहितो गङ्गां पादपूतजलां हरेः भगीरथः स राजर्षिर्निन्ये भुवन पावनीं यत्र स्वपितॄणां देहा भस्मीभूता स्म सेरते रथेन वायुवेगेन प्रयान्तमनुधावति देशान् पुनन्ति निर्दग्धा नाशिञ्चत् सगरात्मजान् यज्ज्वलस्पर्शमात्रेण ब्रह्मदण्डहता अपि सगरात्मजादिवं जग्मुः केवलं देहभस्मभिः भस्मीभूताङ्गसङ्गेन स्वयाश्वर्याताः सगरात्मजाः किं पुनः श्रद्धया देवीं ये सेवन्ते धृतव्रताः न हेतत्परमाश्चर्यं स्वर्धुन्या यदि होदितम् अनन्तचरणाम्भोज प्रसूताय भवच्छिदः सन्निवेश्य मनो यस्मिन् श्रद्धया मुनयो मलात्रैगुण्यं दुष्टजं हित्वा सद्यो यातास्तदात्मतां श्रुतो भगीरथां जज्ञे तस्य नाभो परो भवत् सिन्धुद्वीपततस्तस्माद्वयुतायुस्ततो ऋतुपर्णो नलसखो ये स्वविद्यामयान्नलात् दत्त्वाक्षहृदयं चास्मै सर्वकामस्तु तत्सुतः ततः सुदासस्तत्पुत्रो मदयन्ति पतिर्नृप आहुर्मित्रसाम्यं मे कल्माषाघ्रीमुतः क्वचित् वसिष्ठशापादरक्षोभूदनपत्यपस्वकं रक्षोभूदनपत्यस्वकर्मणा राजोवाच किं निमित्तो गुरो शापसौदासस्य महात्मना एतद्वेदितुमिच्छामः कथ्यतां नरहो यदि श्रीशुक उवाच सौदासो मृगयां किञ्चित् चरन् द्रक्षो जगानामुमोच भ्रातरं सुथ गतप्रतिचिकीर्षया न चिन्तयन्नगं राज्ञः सुदरूपधरो वे गुरवे भोक्तुकामाय पक्त्वा निन्नें नरामिषां परिवीक्ष्यमाणं भगवन् विलोक्य वक्षमञ्जसा राजानमशपत्क्रुद्धो रक्षो हेमं भविष्यसि रक्षकृतं तद्विदित्वा चक्रे द्वादशवार्षिकं सोऽप्यपोञ्जलिनादाय गुरुं सत्त्वं समुद्यत वारितो मदयन्तापोषति पादयोर्जौदिशक्तमवनिं सर्वं पश्य जीवमयं नृभ राक्षसं भावमापन्न पादिकल्मासतां गतव्यबाह्यकाले ददृशे वनौ कौदम्पति द्विजौ क्षुधार्तो जग्रे विप्रं तत्पत्न्याः कृतार्थवत् न भवान् राक्षसः साक्षादिक्ष्वाकुणः महारथः मदयन्ताः पतिर्वीरनाधर्मं कर्तुमर्हसि देहि मे पत्यकामाय अकृतार्थं पतिं द्विजं देहोऽयं मानुषो राजन् पुरुषस्य अखिलार्थतः तस्मादस्य वधो वीर सर्वार्थवद उच्यते एष हि ब्राह्मणो विद्वान् तपशीलगुणान्वित आरिराधईशुर्ब्रह्म महापुरुषसंज्ञितं सर्वभूतात्मभावेन भूतेष्वन्तर्हितं गुणैस्तोऽयं ब्रह्मर्षिवर्यस्ते राजर्षि प्रवराद्विभो कथं वदति धर्मज्ञ वदं पितुरिवात्मज तस्य साधुरपापस्य भ्रूढस्य ब्रह्मवादिनः कथं वदं यथा बभ्रूर्मन्यते सन्मतो भवान् यद्ययं क्रियते वक्षस्तर्हि मां खादपूर्वत न जीविष्ये विना येन क्षणं च मृतकं यथा एवं करुणवासिन्य विलपन्त्यायन् अनाथवत् व्याघ्रपशुमिवाखादत् सौदास शापमोहित ब्राह्मणी वीक्षति दिधि स्वं पुरुषादेन विवक्षितम् शोचन्त्यात्मानमुर्विषमसपत्कुपिता सती यस्यान्विवक्षित पापकामार्ताया पतिस्त्वया तवापि मृत्युराधानादकृतव प्रज्ञदर्शित एवं मित्रसंसतपतिलोकपरायणा तदस्ति निशमिद्धोऽग्नौ प्राश्य भर्तुर्गतिं गतार्विशापो द्वादशाब्दान्ते मैथुनाय समुद्यत विज्ञाय ब्राह्मणी शापं महिष्या स निवारित तत ऊर्ध्वं स तत्याज स्त्रीसुखं कर्मण प्रजाहम्
वसिष्ठस्तदनुज्ञातो मदयन्त्यं प्रजा मदात् सा वै सप्तसमा गर्भमविभ्रन्न व्यजायत जग्नेस्मनुदरं तस्य सुष्मकस्तेन कथ्यते अस्मकान्मूलको यज्ञेय स्त्रीभिः परिरक्षित नारी कवच इत्युक्तो नक्षत्रे मूलको भव तत्तो दशरथ तस्मात् पुत्र एडविडस्तथ राजा विश्वसौ यस्य खट्वाङ्गः चक्रवर्त्यभूत् यो देवैरर्थितो दैत्यान्नवधित युधि दुर्जय मुहूर्तमायुर्ज्ञात्वैत्य स्वपुरं सन्ददे मनः न मे ब्रह्मकुलात् प्राणाकुलदैवान्न चात्मजा न श्रियो न मयि राज्यं न दाराश्चाति वल्लभा न बाल्येऽपि मतिर्मह्यमधर्मे रमते क्वचित् नापश्यमुत्तमश्लोकादन्यात् किञ्चन वस्त्वहं देवै कामवरो दत्तो मह्यं त्रिभुवनेश्वरे न व्रीडेतमहं कामं भूतभावन भावन ये विक्षिप्तेन्द्रियधियो देवास्तेष्वहृदि स्थितं न विन्दन्ति प्रियं शश्वदात्मानं किमुता परे अथेष माया रचितेषु सङ्गं गुणेषु गन्धर्वपुरोजपमेषु रूढं प्रकृत्यात्मनि विश्वकर्तुर्भावेन हित्वा तमहं प्रपद्ये इति व्यवसितो बुद्ध्वा नारायणगृहीतया हित्वान्यभावमज्ञानं ततः स्वं भावमाश्रितः यत्तद्ब्रह्म परं सूक्ष्ममशून्यं शून्यकल्पितं भगवान् वासुदेवेति यं गृह्णन्ति हि सात्वताः